विद्महे महाज्योतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् स्वाहा सर्वज्ञोऽहते सर्वं मयि पूर्णाहुतिः सर्वमेवाप्नोति अथोऽयं मयि पूर्णाहुतिः अस्यामेव प्रतिष्ठति कुसोत्थरान्यः जपसोन्मेधारा सततिमा भूयते घृतस्य वायेन मेधाधारा मुष्पिल्लोके बन्धमानो प्रतिष्ठताज्यं तेजो वसोत्थारादेव देवास्मै तेजो वरुन्धे भोगामावेव सोत्थारादेवावरुन्धे यज्ञामयेत प्राणानस्यामाद्यं ये स्वाहा ॐ गणानां त्वा गणानां गणपतिं गणपतिं त्वा गणानां त्वा गणपतिं हवामहे हवामहे गणपतिं त्वा गणपतिं हवामहे गणपतिं हवामहे हवामहे गणपतिं हवामहे कविं हवामहे गणपतिं हवामहे कविं हवामहे कविं हवामहे हवामहे कविं कवीनां कविगो हवामहे हवामहे कविं कवीनां उपमश्रवस्तमं कवीनां कविं उपमश्रवस्तमं कवीनां उपमश्रवस्तमं ज्येष्ठराज ब्रह्मणां ज्येष्ठराजो ब्रह्मणां ज्येष्ठराजो ब्रह्मणां